ईशावास्योपनिषत् 12तमः मन्त्रः पृष्ठसङ्ख्या 44+100 अंधन्तमः प्रविशन्ति ये असम्भूतिमुपासते ततो भूय इव ते तमः य उ सम्भूत्यामृताः। पदच्छेदः अन्धन् अन्धं तमः प्रविशन्ति ये असम्भूतिम् उपासते ततः भूय इव ते तमः य उ सम्भूत्यां रताः। 14 पदानि मन्त्रेऽस्मिन् सन्ति। अन्धन्तमः प्रविशन्ति यथा पूर्वस्मिन् 9मः मन्त्रः यथा आसीत् तदनुगुणे एव अयं मन्त्रः। अन्धन्तमः प्रविशन्ति ये अविद्यामुपासते ततो भूय इव ते तमः य उ विद्यायां रताः। तो अत्र तदेव सम्भूति एवं असम्भूति इति शब्दद्वयेन अत्र प्रतिपादितम्। तत्र विद्या अविद्या इति शब्दः, अत्र सम्भूति असम्भूति इति शब्दः। तो इदानीं प्रश्नः भवति, विद्या अविद्या इति शब्दः एकवार प्रोक्तः, तो इदानीं सम्भूति असम्भूति इति शब्दः किमर्थम् उच्यते? अवगतम्? तो विद्या इत्यत्र ज्ञानवाची शब्दः, अविद्या इत्युक्ते कर्मवाची शब्दः। अत्र सम्भूति असम्भूति, तत्र भूतिः, भूतिः नाम ऐश्वर्यं। भूतिः नाम ऐश्वर्यम्, असम्भूति नाम अनैश्वर्यम्। तो पुरुषस्य ऐश्वर्यं किं भवति? मदीयं मानमेव मदीयम् ऐश्वर्यं खलु। क्षम्यताम्, ऐश्वर्यं किं भवति पुरुषस्य? धनम् ऐश्वर्यं नास्ति। सः यत् उपासनां कुरुते खलु तत् तस्य ऐश्वर्यम्। आराधनम्, उपासनं, समाधिः, समाधेः विपाकदशा, ध्यानम्, एतत् सर्वमपि पुरुषस्य ऐश्वर्यं विद्यते। अवगतम्? एतत् सर्वं तस्य ऐश्वर्यम्। तो केवल ऐश्वर्यप्राप्त्यर्थम् अर्थात् समाधिप्राप्त्यर्थं यदि यतमानो भवति तदपि योग्यं न। भगवद् आराधनं कर्तव्यं, परन्तु केवल भगवद् आराधनं क्रियते चेत् तेन यत् फलं प्राप्तव्यं तत् फलप्राप्तिः न भवति। तो किं कर्तव्यं? तो असम्भूतेः उपासनां कुर्मः। सम्भूत्या कदाचित् प्राप्तुं न शक्यते चेत् तो असम्भूति अर्थात् मानं, दम्भः, ईर्षा, हिंसा तदेव करोति, कदापि भगवत्प्राप्त्यर्थं यतमानो न भवति। केवल तस्मिन्नेव रतो भवति चेत् स तु अन्धन्तमः प्रविशति, तत्तु निश्चितमेव। मानी पुरुषः, दम्भी पुरुषः, हिंसी पुरुषः, हिंसा करोति यः सः हिंसी, तो तस्य गाढे अंधकारयुक्ते तमसि प्रवेशः भवत्येव, तत्तु निश्चितम्। अवगतम्? तत् कदापि परित्यक्तुं न शक्यते। अवगतम्? परन्तु ते तु अंधे तमसि प्रविशन्ति एव, परन्तु ततः अपि भूये अंधे तमसि नरकलोके के प्रविशन्ति? ये केवल सम्भूत्यां रताः। केवल सम्भूत्यां रताः भवन्ति चेत्, मानं किमपि नास्ति चेत् एतादृक् महत् परिसरस्य निर्माणं कर्तुं शक्यते? मानम् अस्ति अतः क्रियते खलु। भवतु नाम स्वमानं न स्यात्, परन्तु स्वयं यस्य आराधनं कुरुते तस्य मानं तु रक्षणीयमेव।
तत् मानम अस्ति अतः स्वामीनारायण गुरुकुलम अथवा स्वामीनारायण मंदिरम नरनारायण देव ट्रस्ट इत्येवं रूपेण लक्ष्मीनारायण देव ट्रस्ट इत्येवं रूपेण तस्य नाम भवति खलु। बहवः जनाः दानं यच्छन्ति, परन्तु स्वस्य परिवारस्य स्वस्य पूर्वजानां मानं मनसि निधाय एव तत् पत्रिकादिषु नामानि भवन्ति खलु तेषां। शिलालेखाः भवन्ति तन्नाम्ना, अत्र सन्त्येव बहुना। तो तत् मान अपेक्षया एव तेन दानं दत्तं खलु। तो इदानीं तेन दानं दत्तं, तो कियत् महत् कार्यम् अनेन परिसरेण क्रियते। गोशाला, गवां सेवा, ब्राह्मणानां सेवा, साधूनां सेवा, भगवद्भक्तानां सेवा, दरिद्राणां सेवा, रोगीणां सेवा, एतत् सर्वं केन भवति? दानेन भवति। तो दानं केन हेतुना दत्तं? मानरूपहेतुना दत्तम्। अवगतं? तो तदपि अनिवार्यमस्ति। अवगतं? केवलं मानमपि न, मानेन सह आराधनमपि स्यात्। केवलं मानमस्ति चेत् किमपि उपासनं कर्तुं न शक्यते। एतद् आराधनं खलु। दरिद्राणां सेवा क्रियते, रोगिणां सेवा क्रियते, ब्राह्मणानां सेवा, साधूनां सेवा क्रियते। तो तत् एकम् आराधनमस्ति, भगवत्पूजाराधनं विद्यते। अवगतं? समझाय छे ने? हाँ। तो तत् संभूति अपि कर्तव्या, असंभूतिरपि उपासितव्या। तेन च अस्माभिः उपासनं कर्तव्यम् इति मन्त्रस्य सामान्य अर्थः। अत्र सुबोधिनीकारः गोपालन् स्वामी, पृष्ठसङ्ख्या 48+100 सुबोधिनी टीका। उक्तमेव ज्ञानकर्मणोः अंगांगिभावं पुनराह। एतदपि ज्ञानकर्म एव, उपासनं ज्ञानरूपकम् अस्ति। मान दम्भ ईर्षा इत्यादिकं सर्वं किं रूपकं? कर्मरूपकं। तो अंधं तमः प्रविशन्ति नहि जामिता श्रुतीनां। जामिता એટલે કંટાળો। जामिता शब्दस्य अर्थः भवति कंटाळो आवो। तो अत्र श्रुतीनां जामिता नास्ति। एक एव विषयः वारं वारं किमर्थम् उच्यते? द्विरुक्तिदोषः खलु। साहित्ये महान् दोषः अस्ति। साहित्यशास्त्रे द्विरुक्ति जाता चेत् महान् दोषः। न केवलं विषयस्य द्विरुक्ति, शब्दानामपि द्विरुक्ति न भवति। तादृक् साहित्यग्रन्थाः सन्ति। परन्तु अयं साहित्यग्रन्थः न। अत्र श्रुतीनां जामिता नास्ति, नाम जडत्वम्। अवगतं? किमर्थं नास्ति जामिता? यतोहि श्रुतयः नित्यजागरूकाः। भगवद्वाणी खलु, प्रमादिता न भवति, प्रमादयुक्ता वाणी नास्ति। अवगतं? संभूतिः उत्पाद विनाशशाली कर्म बोध्यते। असंभूतिः तच्छून्यम् आत्मस्वरूपं च उच्यते। संभूति शब्देन किम् उच्यते? उत्पाद विनाशशाली कश्चन पदार्थः यस्य उत्पत्तिरपि भवति विनाशोऽपि भवति, तादृशः पदार्थः संभूतिशब्देन उच्यते। असंभूतिशब्देन नाम तच्छून्यत्वं, यस्य उत्पत्तिरपि नास्ति, यस्य विनाशोऽपि नास्ति, तादृशं किम् अस्ति? तो आत्मस्वरूपं तदुच्यते अत्र। अवगतं? ये असंभूतिमुपासते किम् एभिः कर्मभिः नित्य आत्मस्वरूपमेव वयं चिन्तयामः इति ये मुमुक्षामात्रेण अवधूय कर्म केवल ज्ञाननिष्ठायां प्रवर्तन्ते। ये असंभूतिम् उपासते, उपासते, उपास्ते, उपासेते, उपासते। उपासते इति नित्य बहुवचन शब्दः। गते कालांशे मम मुखात् उपासन्ते इति रूपम् आगतम् आसीत्, परन्तु उपासन्ते न भवति, उपासते एव भवति बहुवचनान्तम्। उपास्ते, उपासेते, उपासन्ते, आस्ते, आसेते, आसन्ते, आसते
इत्येवं रूपेण क्षम्यता ये असम्भूतिमुपासते किम् एभिः कर्मभिः नित्य आत्मस्वरूपमेव वयं चिन्तयामः इत्येवं रूपेण कर्मभिः किं वा प्रयोजनं न आत्मस्वरूपं चिन्तयामः अस्माकं सम्प्रदायेपि बहवः तथा आसन् खलु किमर्थम् एतत् सेवा कर्तव्या भगवत्कालेपि किमर्थम् एतत् सर्वं कर्तव्यम् आत्मस्वरूपं चिन्तयन्तु अवगतम् इत्येवं रूपेण अस्ति प्रसङ्गाः बहवः मुमुक्षा मात्रेणैव अवधूय कर्म केवल ज्ञाननिष्ठायां प्रवर्तन्ते कर्म अवधूय कर्मणे धोई नाखे किमपि कर्तव्यस्य आवश्यकता नास्ति कुत्र प्रवर्तन्ते केवल ज्ञाननिष्ठाया ज्ञाननिष्ठां विना किमपि अस्माभिः न कर्तव्यं न विधेयम् अवगतम् ते कुत्र प्रविशन्ति ते अन्धन्तमः प्रविशन्ति ज्ञाननिष्ठा असिद्ध्या संसारमेव प्राप्नुवन्ति यदि ज्ञाननिष्ठा सिद्धा नास्ति चेत् कुत्र प्राप्स्यन्ति इमे संसारमेव प्राप्स्यन्ति खलु तो ज्ञाननिष्ठा सिद्धा कदा भवति यदा कर्म सम्यक् क्रियते तदानीं ज्ञानं सिद्धं भवति कर्म विना ज्ञानं साधयितुं न शक्यते अवगतं कर्मणा ज्ञानं पश्यन्तु कश्चन डॉक्टर MBBS जातः MS जातः अथवा तत्र उत्तमां पदवीमपि प्राप्तवान् परन्तु प्राक्टिस् न करोति चेत् अभ्यासं न करोति चेत् केवलं डिग्री अस्ति उत्तमः भवितुमर्हति कश्चन डॉक्टर नाभवत् केवल नर्स् वर्तते परन्तु जीवनस्य 40 वर्षाणाम् अनुभवः कर्म वर्तते 40 वर्षाणाम् अनुभवः तो तदपेक्षया उत्तम डिग्री उपाधिं प्राप्त पुरुष अपेक्षया सः साधारणोऽपि सेवकः अपि उत्तमः वैद्यः भवितुमर्हति किमर्थं कर्म अत्यधिकमस्ति अतः केवलज्ञानं सम्प्राप्तं तेन सिद्धिः भवितुं नार्हति अवगतं ज्ञाननिष्ठा असिद्ध्या संसारमेव प्राप्नुवन्ति ये सम्भूत्याम् उकारः एवार्थः उ इति कारः यः वर्तते एवार्थकः एव निपातः अयं निपातः वर्तते उकारः एवार्थः सम्भूत्यामेव केवलकर्मणि एव रताः केवलकर्मणि एव ये रताः सन्ति कर्म विना किमपि न चिन्तयन्ति किमपि न पश्यन्ति किमपि न श्रोष्यन्ति अवगतं ते ततः अपि अपेक्षया अन्धन्तमः प्रविशन्ति केवलकर्मणि रतो भवति चेत् तस्यापि किमपि प्रयोजनं न આપણે જોયા જ છે ને 25 વર્ષથી ગેટકીપર હોય છે પ્રગતિ રેવ નાસ્તિ અને ઘણા એક વર્ષ રહ્યા હોય અને પ્રમોશન ભવતિ પ્રગતિ ભવતિ અવગतं केवल कर्मणा किमपि प्रयोजनं नास्ति किमपि ज्ञानमपि सम्पादनीयम् अवगतं पश्यतु अयं सामान्य अर्थः इदानीं विशिष्ट अर्थः भाष्यकाराः वदन्ति अन्यथापि योजनान्तरम् अन्यार्थः अपि अत्र चिन्तयितुं शक्यते यद्वा एवं मुक्तिसाधनं परमात्मोपासनं कर्मयोगाङ्गकमुक्तं कर्मयोगाङ्गकम् उक्तम् अथ उपासकेन फलपर्वणोः प्रतिबन्धनिवृत्ति ब्रह्मप्राप्त्योः उभयोः अपि अनुसन्धानं कर्तव्यमिति वक्ष्यन् आदावेकैकमात्रानुसन्धानं निन्दति अंधम् इति अन्य अर्थः चिन्त्यते હવે અલગ રીતે અર્થ કરે છે एवं मुक्ति साधनं परमात्मोपासनं कर्मयोगांगकम् उक्तम् मुक्ति साधनं परमात्म उपासनं यद्वर्तते तत् कर्मयोगांगकं वर्तते नाम कर्मयोगः तस्य अंगकः परमात्मोपासनं कर्तव्यं चेत् तस्य एकम् अंगं कर्मयोगोऽपि अस्ति
અંગમ ત્યક્ત્વા અંગિનમ પ્રાપ્તુમ ન શક્ય. તમે એવું કહો કે આ મારો હાથ નથી જોતો પણ મારી જરૂર છે, તથા ભવિતમર્હતિ. તમે ભલે આવો પણ તમારા પગ અંદર ના આવવા જોઈએ, કે તમારું પેટ અંદર ના આવવું જોઈએ. બાકી તમે ભલે તમે મંજૂર છો પણ તમારું પેટ અમને મંજૂર નથી. તથા ભવિતમર્હતિ. હા, અંગી યદિ પ્રાપ્તવ્ય તો અંગમ તો પ્રાપ્તમેવ ભવતિ. યદિ અંગમ ન પ્રાપ્યતે ચેત અંગિનમપી ન પ્રાપ્તુમ શક્યતે. હા, તો કર્મયોગ પરમાત્મોપાસનસ્ય એકમ અંગમ. અવગતમ. અથ ઉપાસકેન કિમ કર્તવ્યમ ફલપર્વણોઃ પ્રતિબંધ નિવૃત્તિ બ્રહ્મ પ્રાપ્ત્યોઃ ઉભયોઃ અપી અનુસંધાનમ કર્તવ્યમ. ફલપર્વણોઃ નામ પ્રતિબંધ નિવૃત્તિ બ્રહ્મ પ્રાપ્ત્યોઃ ઉભયો ફલપર્વમ. અત્ર ફલદ્વયમ વર્તતે. કિમ કિમ ફલમ? પ્રતિબંધસ્ય નિવૃત્તિઃ સ્યાत्. પ્રતિબંધનમ નામ અવરોધઃ. મયા માનસી પૂજા કર્તવ્યા. ભગવતે અદ્ય મમ ઉપવાસઃ. માનસી પૂજા કર્તવ્યા. તો તસ્મિन् સમયે ગુલાબજાંબુ મમ કૃતે પ્રતિબંધકમ ભવતિ. વારંવારમ તદ આગચ્છતિ. અવગતમ? તો પ્રતિબંધ નિવૃત્તિ સ્યાत्. તો તત પ્રતિબંધસ્ય નિવૃત્તિ યાવત પર્યંતમ ન ભવતિ તાવત પર્યંતમ આત્મોપાસનમ ભગવદુપાસનમ કર્તુમપી ન શક્યતે. માનસી પૂજા કર્તુમ ન શક્યતે, આરાધનમ કર્તુમ ન શક્યતે, પ્રાતઃ પૂજા કર્તુમ ન શક્યતે. નિદ્રા પ્રતિબંધકા વર્તતે. નિદ્રા પ્રતિબંધકા. તો નિદ્રાયાः પરિત્યાગો ન ભવતિ તાવત પર્યંતમ પ્રાતરુપાસનમ ભવિતુમ નાર્હતિ. અવગતમ? તો પ્રતિબંધ નિવૃત્તિ ઇતિ એકમ ફલમ. દ્વિતીયં ફલમ કિમ? બ્રહ્મ પ્રાપ્તિ ઇતિ પૃથક ફલમ. બ્રહ્મ પ્રાપ્તિ પૃથક ફલમ અસ્તિ. કેવલ પ્રતિબંધ નિવૃત્તિ ન ભવે, બ્રહ્મ પ્રાપ્તિરપી સ્યાत्. તો ઉભયોઃ અપી અનુસંધાનમ કર્તવ્યમ. કેવલ પ્રતિબંધક નિવૃત્તેઃ એવ અનુસંધાનમ ક્રિયતે તો તેન બ્રહ્મ પ્રાપ્તિ ન ભવતિ. કેવલ બ્રહ્મ પ્રાપ્તેઃ એવ અનુસંધાનમ ક્રિયતે તો પ્રતિબંધ નિવૃત્તિ ન જાતા તો બ્રહ્મ કથમ પ્રાપ્તમ ભવતિ. અવગતમ? તો ઉભયોઃ અપી અનુસંધાનમ કર્તવ્યમિતિ વક્ષ્યन् આદૌ એકૈકમાત્ર અનુસંધાનમ નિંદતિ. એતદ વક્તવ્યમ. તો વક્ષ્યતિ તत्, પરંતુ તત્પૂર્વમ એકૈકસ્ય માત્રસ્ય અનુસંધાનમ યદ ભવતિ ખલુ તસ્ય નિંદામ ક્રિયતે. ઇદાનીમ નિંદનમ ક્રિયતે. નિંદતિ તत् અંધમ ઇતિ. તો છાંદોગ્યોપનિષદિ ધૃત્વા શરીરમકૃતમ કૃતાત્મા બ્રહ્મલોકમ અભિસંભવાની ઇતિ છાંદોગ્યે અષ્ટમ પ્રપાઠકે ત્રયોદશ ખંડે પ્રથમઃ મંત્ર પ્રથમઃ અનુવાકઃ. ધૃત્વા શરીરમ ધૃત્વા. ધૃત્વા ઇત્યુક્તે ધૃત્વા ઇત્યુક્તે ધૃત્વા ન પ્રક્ષાલનમ કૃત્વા. શરીરમ પ્રક્ષાલ્ય ઇત્યર્થઃ. અવગતમ? શરીરમ પ્રક્ષાલ્ય. શરીરમ કિમर्थं પ્રક્ષાલિતવ્યમ? શરીર પ્રક્ષાલનમ કિમर्थं ભવતિ? શોધનાય ખલુ. પ્રાતઃ સ્નાનમ કિમर्थं ક્રિયતે? દેહશુદ્ધ્યર્થમ. પંચગવ્ય પ્રાશનમ કિમर्थं ક્રિયતે? દશવિધ સ્નાનમ કિમर्थं ક્રિયતે? શરીરશુદ્ધ્યર્થમ. તો ધૃત્વા શરીરમ અકૃતમ કૃતાત્મા બ્રહ્મલોકમ અભિસંભવાની. અનંતરમ કૃતાત્મા પુરુષઃ બ્રહ્મલોકમ અભિસંભવાની. બ્રહ્મલોકમ પ્રાપ્નોમિ. અવગતમ? ઇત્યત્ર અભિહિતા પ્રાપ્તિ સંભૂતિ તતોન્યા અસંભૂતિ. અભિહિતા પ્રાપ્તિ યા વર્તતે સા સંભૂતિ. સંભૂતિ શબ્દસ્ય યોજનાંતરે કः અર્થः ક્રિયતે? અભિહિતસ્ય પ્રાપ્તિ નામ બ્રહ્મલોકસ્ય પ્રાપ્તિ સંભૂતિ. અને બ્રહ્મલોકસ્ય અપ્રાપ્તિ તત અસંભૂતિ. બ્રહ્મલોક ઇતરમ યદસ્તિ તત અસંભૂતિ. અવગતમ? સ્પષ્ટમ? અબ્રાહ્મણ ઇત્યાદૌ યથા બ્રાહ્મણાત અન્યઃ ક્ષત્રિયઃ સાન્નિધ્યાદ ઉપસ્થાપ્યતે
तथा प्रकृते ब्रह्मप्राप्तेः अन्या तत्सन्निहिता पूर्वभाविनी प्रतिबन्धकनिवृत्तिरूप आत्यन्तिकप्रकृतिनिवृत्तिः असम्भूतिशब्देन उच्यते। ब्रह्मप्राप्ति अन्या या वर्तते असम्भूति, तो अन्या सर्वमपि भवति खलु। इदं पत्रमपि ब्रह्मप्राप्ति असम्भूति, ब्रह्मप्राप्ति अन्यं वर्तते इदं पत्रमपि। अहमपि ब्रह्मप्राप्ति अन्यः, इदम् उपनेत्रमपि ब्रह्मप्राप्ति अन्यम्, अयं ग्रन्थोऽपि ब्रह्मप्राप्ति अन्यः, इयं दूरवाणी अपि ब्रह्मप्राप्ति अन्या वर्तते। तो किम् असम्भूतिशब्देन दूरवाणी अवबुध्यते अथवा अहम् अवबोधितो भवामि? किं भवति? अन्यशब्देन को अर्थः? तो तत्र उच्यते अब्राह्मणः इत्यादौ कः अर्थः? ब्राह्मणात् अन्यः यः, तो ब्राह्मणात् अन्य अत्यन्त समीपे कः भवति? क्षत्रिय। अनन्तरं अन्यजातीयः पुरुषो भवति। अवगतं? तो ब्राह्मणात् अन्यः क्षत्रियस्य सान्निध्यम् अस्ति, अत्यन्तं सामीप्यम् अस्ति। तो ब्राह्मणात् अन्यः इत्यत्र सर्वादौ कः बुध्यते? क्षत्रियः बुध्यते। तद्वदेव अस्मिन् विषये ब्रह्मप्राप्तेः अन्या, तो ब्रह्मप्राप्तेः सान्निध्यं सन्निहितं किम् अस्ति? तो तत्पूर्वभावी। तो ब्रह्मप्राप्तेः पूर्वभावी किं भवति? ब्राह्मणात् अन्यः, तो ब्राह्मणपूर्वभावी क्षत्रियः। तो तद्वदेव ब्रह्मप्राप्तेः अन्यः, तो ब्रह्मप्राप्तेः अन्यपूर्वभावी कः? किम् अस्ति पूर्वभावी? ब्राह्मणात् अन्यः, ब्राह्मणात् अन्यः कः? क्षत्रियः। किमर्थं क्षत्रियः? अत्यन्तं सान्निध्यं क्षत्रियस्य, नाम तत्पूर्वं क्षत्रियो भवति। अवगतं? तत्पूर्वं तो पूर्वभावी अवस्था क्षत्रियस्य अवस्था। तो तद्वदेव ब्रह्मप्राप्तिः नाम भगवत्प्राप्तिः। तो भगवत्प्राप्तेः पूर्वं किं भवति? प्रकृतिः न भवति, पूर्वं पूर्वभावी कर्म भवति। अवगतं? तदेव प्रकृतौ एव कर्म भवति खलु। प्रकृतौ स्थित्वैव अत्र प्रकृते इति शब्दः प्रकृतिं न बोधयति। प्रकृते नाम अस्मिन् विषये प्रकृतमनुसरामः इति वदामः खलु। तो प्रकृते नाम अस्मिन् विषये ब्रह्मप्राप्तेः अन्या तत्सन्निहिता पूर्वभाविनी किम् अस्ति? कर्म। आत्यन्तिकप्रकृतिः। प्रकृतिमण्डलं कीदृशं? कर्म एव कारयति। प्रकृतिमण्डलं निरन्तरं कर्म कारयति। एकं समाप्तं नूतनं समाप्तं तृतीयं समाप्तं चतुर्थम्। अध्ययनं कृतं तो गृहस्थाश्रमं प्रविशतु। गृहस्थाश्रमे प्रविष्टः तो सन्ततिः कर्तव्या। सन्ततिः जाता, इदानीं तस्य अभ्यासः कारणीयः। सः जातः, इदानीं पुनः तस्य विवाहो कारणीयः। तस्य विवाहो जातः, तद् गृहे पुत्राः भवेयुः। पुत्रा जाता, इदानीं तस्य पुनः अध्ययनादिकं संस्कारः। तो इयं प्रकृतिः कीदृशी आत्यन्तिकी वर्तते। एतस्य चक्रं चलन् एव भवति। भवतामपि तथैव। साधु जाता, साधु दीक्षा प्राप्ता, इदानीं शान्तिः। किं शान्तिः अस्ति? अध्ययनं कर्तव्यम्। अध्ययनं जातम्, इदानीं शान्तिः। इदानीं कथा कर्तव्या, सेवा कर्तव्या, विचरणं कर्तव्यं। तत् जातं, तो इदानीम् एतस्याः संस्थायाः परिपालनं कर्तव्यं। तो शान्तिः कुत्र वर्तते? प्रकृतौ कुत्रापि शान्तिः नास्ति। आत्यन्तिकप्रकृतिः। तो सा आत्यन्तिकप्रकृति कृते असम्भूतिशब्द वर्तते। अवगतं? तो तस्य सा प्रकृतिरेव प्रतिबन्धका अस्ति। अवगतं? सा प्रकृतिरेव प्रतिबन्धका। તમે જ કહો છો ને કે આટલું બધું કામ એમાં પાકું ક્યારે કરવું? प्रतिबन्धकम्। अवगतं? तामेव असम्भूतिम् इति शब्देन उच्यते। अवगतं? चलो आगळ। ये उपासते ये प्रकृति संबंध निवृत्ति मात्रं फलतया चिन्तयन्ति न ब्रह्म प्राप्तिं ते
अंधन्तमः प्रविशन्ति। ये केवल असंभूतिम् उपासते, केवल प्रतिबंधक निवृत्ति भवतु, प्रतिबंधक निवृत्ति भवतु, प्रतिबंधक निवृत्ति भवतु, आत्यंतिक प्रकृतेः निवृत्तिः भवतु इत्येवं रूपेण प्रतिबंधके एव चिन्तयति। अवगतम्? नरकमेव प्राप्नोति। ब्रह्मानुभवरहितं केवलं विशिष्यम्। अवगतम्? यथा अस्ति खलु एका कथा, द्वौ ब्रह्मचारिणौ आस्ताम्, एकः गुरु अपरः शिष्यः। मध्ये मार्गे गच्छतः आस्ताम् उभावपि नदीतीरे आगतवन्तौ। तत्र एका स्त्री नदी मध्ये अवगाहमाना आसीत्, मां सेवताम् इति उच्यमाना आसीत्। तो ब्रह्मचारी गुरु यः आसीत् कदापि स्त्रीस्पर्शः न कृतः। सः तत्र गत्वा तां स्त्रीं कथमपि तस्मात् बहिर्निस्सार्य तीरे स्थापयति। अनन्तरम् उभावपि गच्छतः इयं घटना तत्र सम्पन्ना। अनन्तरम् एकमासानन्तरं तस्य शिष्यः अत्यन्तव्याकुलो आसीत्, अत्यन्तव्याकुलः। एकमासात् सः गुरु पश्यति ब्रह्मचारिणं, व्याकुलं मुखं तस्य पश्यन् आसीत् सः। एकवारं गुरु पृष्टवान्, किमर्थम् एतावत् व्याकुलता भवद्मुखे दृश्यते? तदानीं सः शिष्यः उक्तवान्, भवता पूर्वम् उपदिष्टं स्त्रीस्पर्शः न कर्तव्यः, स्त्रीस्पर्शः न कर्तव्यः, तन्मुखमपि न द्रष्टव्यं, सा यस्मिन् मार्गे गच्छति आगच्छति तन्मार्गमपि अस्माभिः न प्रवेष्टव्यम् इति उपदेशः दत्तः। परन्तु मासात् पूर्वं भवता तस्य स्कन्धे स्थापयित्वा स्कन्धे ताम् आरुह्य नदीतीरे आनीता खलु सा, तत् मम मनसि अत्यन्त व्यग्रता वर्तते, तेन च पीडा अस्ति। तदानीं गुरुः उपदिशति, मया तु एकवारं स्वीकृता, परन्तु भवता तु आमासं तस्य आरोहणं तस्याः कृतम्। अवगतं? सा त्वया आरोहिता। अतः तन्न कर्तव्यं। तो केवल प्रतिबंधक निवृत्ति एव चिन्त्यते चेत् एतादृशी समस्या भवति। तो सारः अवगन्तव्यः। स्पष्टं? तो अग्रिमं वयं श्वः पश्यामः।